ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ದೇವರ್ಷಿ ನಾರದರು ಬರೆದ ಗಜಾನನ ಸ್ತೋತ್ರದ 2 ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಮುದ್ಗಲ ಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಳ್ಳಲಾಗಿದೆ. ಈ ಅದ್ಭುತ ಹಾಗೂ ಅಪರೂಪದ ಶಕ್ತಿಶಾಲಿ ಗಜಾನನ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸರ್ವಕಾರ್ಯ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ, ಕಾಮಿತ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಹಾಗೂ ಸುಖ ಶಾಂತಿ ದೊರೆಯುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರವಣ ಮಾಡಿ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಪಿತ್ತವೃದ್ಧಿಯಾದರೆ ಹಲವು ರೀತಿಯ ಸಮಸ್ಯೆಗಳು ಕಂಡುಬರುತ್ತವೆ. ಹಾಗಾಗಿ ನಾವು ಇಂದು ಪಿತ್ತ ಶಮನಕ್ಕೆ ಒಂದು ಮನೆಮದ್ದನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಈ ಮನೆಮದ್ದು ತುಂಬಾ ಸರಳವಾಗಿದೆ. ಪಿತ್ತವೃದ್ಧಿಯ ಲಕ್ಷಣ ಕಾಣಿಸಿಕೊಂಡಾಗ 7 ಮೆಂತೆ ಸೊಪ್ಪನ್ನು ತುಪ್ಪದಲ್ಲಿ ಹುರಿದು ಸೇವಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರ ಶ್ರವಣ ಮಾಡುವಾಗ ಗಜಾನನ ದೇವ ಕಾಪಾಡಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಸುಸಿದ್ಧಿದಂ ಭಕ್ತಜನಸ್ಯ ದೇವಂ ಸಕಾಮಿಕಾನಾಮಿಹ ಸೌಖ್ಯದಂ ತಂ. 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 ಸುಸಿದ್ಧಿದಂ ಭಕ್ತಜನಸ್ಯ ದೇವಂ ಸಕಾಮಿಕಾನಾಮಿಹ ಸೌಖ್ಯದಂ ತಂ.
सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् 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 सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम्
सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम्
सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम् सुसिद्धिदं भक्तजनस्य देवं सकामिकानामिह सौख्यदं तम्